प्रिय भक्तों, आज मैं आप सभी के सामने जगत के पालनहार भगवान विष्णु जी का एक बहुत ही महत्वपूर्ण संदेश लेकर आई हूँ। यह संसार कर्म और संघर्षों से भरा हुआ है। हर कोई अपने जीवन में सुख, शांति और समृद्धि की कामना करता है, लेकिन अक्सर बाधाएं हमारे मार्ग को रोक देती हैं। इन सभी बाधाओं से मुक्ति पाने, जीवन में हर प्रकार की सफलता और धन पाने का एक दिव्य मार्ग है। यह मार्ग है भगवान श्री विष्णु का पवित्र मंत्र। यह मंत्र अत्यंत शक्तिशाली है। जो भी भक्त इस मंत्र का 108 बार श्रद्धा और विश्वास के साथ जाप करता है, उसे श्री हरि के आशीर्वाद से हर तरह की बाधाओं से मुक्ति मिलती है और वह अपनी सभी इच्छाओं को प्राप्त करता है। यह मंत्र न केवल आपको बाहरी सुख देता है, बल्कि आपके मन को भी शुद्ध करता है। प्रिय भक्तों, मैं आपको विष्णु पुराण की एक कथा सुनाती हूँ। यह उस समय की बात है जब धरती पर राक्षसों का अत्याचार बहुत बढ़ गया था। मनुष्य और देवता सभी परेशान थे। तब देवताओं ने श्री विष्णु की शरण ली। उन्होंने श्री विष्णु का आवाहन किया और उनकी प्रार्थना सुनी गई। श्री विष्णु ने नारायण रूप में प्रकट होकर देवताओं के साथ मिलकर मंत्रों का जाप किया और अपनी दिव्य शक्तियों से राक्षसों का नाश किया। मंत्रों के जाप से ही उन्हें वह शक्ति मिली थी जिसने हर बाधा को समाप्त कर दिया था। यह मंत्र कोई साधारण मंत्र नहीं है। यह ब्रह्मांड की दिव्य शक्तियों से जुड़ा हुआ है। जब आप इस मंत्र का 108 बार जाप करते हैं, तो श्री विष्णु स्वयं आपके जीवन में प्रवेश करते हैं और अपने भक्तों की हर कठिनाई को दूर करते हैं, चाहे वह धन की कमी हो, कोई शारीरिक समस्या हो या मानसिक अशांति। श्री हरि के इस पवित्र मंत्र का 108 बार जाप करने से हर समस्या का समाधान होता है। प्रिय भक्तों, हम सभी जानते हैं कि जहाँ श्री विष्णु जी का नाम लिया जाता है, वहाँ देवी लक्ष्मी भी प्रसन्न होती हैं। माँ लक्ष्मी जो धन और समृद्धि की देवी हैं, वे भी श्री विष्णु जी के भक्तों पर अपनी कृपा बरसाती हैं। जब आप श्रद्धा से श्री विष्णु जी के मंत्र का जाप करते हैं, तो माँ लक्ष्मी स्वयं आपके जीवन में धन और वैभव की वर्षा करती है। तो प्रिय भक्तों, अगर आप अपने जीवन में सच्ची समृद्धि, शांति और सफलता पाना चाहते हैं, तो इस मंत्र का 108 बार जाप या श्रवण जरूर करें। यह मंत्र आपके जीवन की हर बाधा को समाप्त करेगा और आपके सभी सपनों को साकार करेगा। अगर आप सच्चे मन से इस मंत्र का जाप करेंगे, तो श्री विष्णु स्वयं आपके जीवन में आएंगे और आपको हर प्रकार की समृद्धि और आशीर्वाद प्रदान करेंगे। जब आप इस मंत्र का जाप करेंगे, तो आपके जीवन में अद्भुत परिवर्तन आएंगे। आपका स्वास्थ्य उत्तम होगा, आपके धन में वृद्धि होगी और आपको मानसिक शांति प्राप्त होगी। तो प्रिय भक्तों, आज से ही श्री विष्णु जी के इस मंत्र का 108 बार जाप या श्रवण करना शुरू करें। भगवान विष्णु जी का आशीर्वाद सदा आपके साथ रहेगा। कृपा पाने के लिए इस वीडियो को दिल से एक लाइक करके हमारे चैनल सनातन ज्ञान को सब्सक्राइब करें और कमेंट में जय लक्ष्मी नारायण लिखना बिल्कुल ना भूलें। तो चलिए हमारे साथ इस मंत्र का स्मरण करिए। ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय। गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय। गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय। गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।